तमस्तु मा विद्विषावहै। ओम शांति शांति शांति। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। सर्वेभ्यः नमो नमः। संस्कृतवर्गाय अद्य संस्कृतवर्गस्य उपान्त्यदिनम् अस्ति। अद्य संस्कृतवर्गस्य 20तमः दिवसः अस्ति। अद्य वासराणां नामानि इतोपि केचन बिन्दवाः तान् पश्यामः। वासराणां नामानि वयं सर्वे जानीमः, किन्तु जिह्वायाम् एते शब्दाः नृत्यन्तु। तदर्थे वयं एकवारं पुनः पठामः। वयं जानीमः, किन्तु एते शब्दाः जिह्वायां नृत्यन्तु। अतः एकवारं शीघ्रं पठामः, पठित्वा अवगच्छामः, अवगम्य वदामः। वा ल्यप् तुमुन् एतान् प्रत्ययान् वयं सर्वे दृष्टवन्तः। पश्यतु, रविवासरः मराठी मध्ये वार, संस्कृत मध्ये स योजयतु। वासर वार वासरः सरलम्। रविवासरः, सोमवासरः सोमवार सोमवासरः, मंगलवासरः मंगलवार मंगलवासरः, बुधवासरः बुधवासरः, गुरुवासरः शुक्रवासरः, शनिवासरः। बहु सरलमस्ति। म्यूट् करोतु, तूष्णीं भवन्तु, म्यूट् करोतु। रविवासरः, सोमवासरः, मंगलवासरः, बुधवासरः, गुरुवासरः, शुक्रवासरः, शनिवासरः वयं सर्वे जानीमः। अग्रे पश्यन्तु। अद्य एतत् इतोपि महत्वपूर्णमस्ति। सर्वे ध्यानेन पश्यन्तु, वदन्तु च। अद्य आज। अद्य इत्युक्ते किम्? वदन्तु। आज। आज। अद्य अद्य कः वासरः? अद्य शनिवासरः। अद्य शनिवासरः। अद्य शनिवासरः। श्वः श्वः टुमारो। अद्य शनिवासरः, श्वः कः वासरः? श्वः रविवासरः। श्वः रविवासरः। अद्य शनिवासरः, श्वः रविवासरः। परश्वः परश्वः, श्वः उद्या, परश्वः परवा। अद्य आज, श्वः उद्या, परश्वः। अद्य शनिवासरः, परश्वः कः वासरः? परश्वः सोमवासरः अस्ति, भविष्यति। प्रपरश्वः तेरवा। अद्य, श्वः, परश्वः, प्रपरश्वः। परश्वः मंगलवासरः। हाँ, प्रपरश्वः मंगलवासरः अस्ति। पश्यन्तु एकवारम्। अद्य म्यूट् म्यूट् म्यूट्। यदा अहं वदामि तदा तूष्णीं भवन्तु। ध्वनिक्षेपकान् तूष्णीं कुर्वन्तु। ध्वनिक्षेपक माइक
तान् तूष्णीं कुर्वन्तु श्वः उद्या परश्वः पर्वा प्रपरश्वः तेरवा अस्तु अग्रे पश्यन्तु अद्य सर्वे जानन्ति अद्य ह्यः ह्यः यस्टरडे अद्य शनिवासरः ह्यः कः वासरः आसीत् प्रश्नं शृण्वन्तु ह्यः आसीत् वदन्तु ह्यः ह्यः शुक्रवासरः आसीत् ह्यः शुक्रवासरः आसीत् ह्यः शुक्रवासरः आसीत् पश्यतु परह्यः परह्यः कः वासरः अस्ति पर अद्य शनिवासरः ह्यः शुक्रवासरः परह्यः कः वासरः ह्यः गुरुवासरः आसीत् आसीत् परह्यः गुरुवासरः आसीत् सर्वे वदन्तु सर्वे किमर्थं तूष्णीं भवन्ति सर्वे वदन्तु प्रपरह्यः अद्य शनिवासरः ह्यः शुक्रवासरः परह्यः गुरुवासरः प्रपरह्यः कः वासरः आसीत् प्रपरह्य ह्यः ह्य ह्यः प्रपर हे, सर ते काय ते ह आहे ना हानीय हानीय ह्य ह्य ह्यः ह्य बुधवासरः आसीत् ह्यः ह्यः ह्य ह्य ह्यः अस्तु इदानीं नौ आता इदानीं इदानीं पश्यतु इदानीं आता इदानीं शनिवास शनिवास इदानीं अस्तु। पश्यतु यदि यदि जर आज यदि रविवासरः अस्ति तर्हि श्वः किं परश्वः किं ह्यः किं परह्यः किं श्वः परश्वः प्रपरश्वः ह्यः परह्यः प्रपरह्यः किं किम् अस्ति वदन्तु एकम् एकम् एकः एकः छात्रः वदति अद्य रविवासरः तर्हि किं किं वदन्तु श्वः परश्वः सर्वं श्वः एकनिमिषम् अद्य शनिवासरः स्वीकृत्य वदन्तु अद्य शनिवासरः सन्तोष दादा वदतु श्वः अद्य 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 शनिवासरः अस्ति आम् श्वः रविवासरः एकः एव छात्रः अद्य श्वः परश्वः प्रपरश्वः सर्वं वदति एकः एव अनन्तरम् एकः एव छात्रः सर्वं वदति अद्य शनिवासरः अस्ति श्वः रविवासरः अस्ति परश्वः सोमवासरः अस्ति परश्वः मंगलवासरः अस्ति अस्तु इदानीं ह्यः जरा तुम्हाला अवघड जाते ह्यः सर आता ते अस्तु किरण भगिनी कथं वदति पश्यतु किरण भगिनी अद्य शनिवासर अद्य शनिवासरः अस्ति श्वः रविवासरः अस्ति
परश्वः सोमवासरः अस्ति प्रपरश्वः मंगलवासरः अस्ति ह्यः बरोबर आहे. ह्यः शुक्रवासरः आसीत् वेरी गुड उत्तमम् उत्तमम् ह्यः गुरुवासरः आसीत् परह्यः बुधवासरः आसीत्. उत्तमं सर्वं सम्यक् एव हा बीना भगिनी प्रयत्नं हा अद्य शनिवासरः यद् अद्य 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 शनिवासरः अस्ति श्वः उत्तमम् रविवासरः अस्ति परश्वः सोमवासरः अस्ति प्रपरश्वः मंगलवारः अस्ति मंगलवासरः मंगलवासरः अस्ति ह्यः परह्यः न सर ह्यः ह्यः आदौ ह्यः पश्यतु ह्यः परह्यः परह्यः न ह्यः अद्य ह्यः शनिवासरः ह्यः ह्यः अनन्तरं परह्यः अनन्तरं प्रपरह्यः ह्यः बुधवासरः अस्ति ह्यः बुधवासरः अस्ति पर न सर परह्यः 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 ह्यः शनि शुक्रवासरः अस्ति अद्य शनिवासरः ह्यः शुक्रवासरः वदतु इदानीं हा परत बोलू सर अद्य ह्यः परह्यः एकवारं पुनः वदतु दोषः आसीत् अतः अद्य शनिवासरः अस्ति श्वः ह्यः श्वः झालंय ना पूर्ण श्वः परश्वः तुम्ही बोलले ह्यः म्हणा ह्यः शुक्रवासरः अस्ति उत्तमं परश्वः परह्यः काय सर परह्यः श्व सगळे बोललेत का नाही इथं स्क्रीनवर बघा दिसतंय तुम्हाला येतं एक एक शब्द नाही आलेला आहे सर मला नाही दिसत आहे. एक नंबर पुन्हा शेअर करतो हा त्याच्यामुळे मी एक शब्द दाखवतो तुम्हाला आणि तुम्ही ते वेगळं आता दिसतंय हा दिसतंय सर बघा आता अद्य हो अद्य दिसलं आता ह्यः आलं का हो आलं आलं पुन्हा ह्यःचं वाक्य ह्यला शुक्रवार ना सर शुक्रवासर ना ह्य शुक्रवासरः अस्ति आता परह्यः शनिवार सर शनिवासर ह्यः म्हणजे काय सर मला ना कॉल होता तेव्हा तुम्ही हे सांगितलं तेव्हा रामकृष्ण हरी श्वः म्हणजे काय श्व म्हणजे उद्या हा मग ह्यः म्हणजे काय काल ह्य म्हणजे काल का हा हे सगळं मागे काल. अद्य श्वः परश्वः पुढे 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 ह्यः परह्यः प्रपरह्यः मागे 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 आणि परह्यः म्हणजे सर परह्यः म्हणजे एक दिवस मागे प्रपरह्यः म्हणजे अजून एक दिवस मागे म्हणजे कालच्या पण नंतरचा ओके अस्तु सर पश्यतु एकवारं सर्वे पश्यन्तु अद्य शनिवासरः श्वः रविवासरः परश्वः म्यूट् परश्वः सोमवासरः प्रपरश्वः मंगलवासरः ह्यः शुक्रवासरः अद्य शनिवासरः ह्यः शुक्रवासरः परह्यः गुरुवासरः प्रपरह्यः बुधवासरः अस्तु अग्रे गच्छामः पश्यन्तु उत्तमम् अस्ति सर्वम् इदानीं लघु लघु बिन्दवाः
तान् बिन्दून् पठामः. अपि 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 शृणोतु. बालकः भोजनं खादति. ओके. बालकः आम्रफलं खादति. बालकः किं खादति? आम्रफलम्. पूर्णवाक्यात्. बालकः आम्रफलं खादति. फलं खादति. बालकः आम्रफलं खादति. बालकः आम्रफलं खादति. सेवफलम् अपि खादति. सेवफलम् अपि खादति. बालकः सेवफलं खादति. बालकः द्राक्षाफलम् अपि खादति. बालकः द्राक्षाफलम् अपि खादति. आम्रफलं सेवफलं द्राक्षाफलम् अपि खादति. बालकः आम्रफलं खादति. सेवफलं खादति. द्राक्षाफलम् अपि खादति. अग्रे कलिंगडला आता आठवत नाही. पुरुषः सः ऊरुकं धरति. सः किं धरति? ऊरुकं धरति. धरति. धौतवस्त्रम् अपि धरति. धौतवस्त्रम् अपि धरति. सः क्षम्यतां. सः ऊरुकं धरति. धौतवस्त्रम् अपि धरति. पश्यन्तु. अहं रामं पूजयामि. अहं रामं पूजयामि. कृष्णम् अपि पूजयामि. कृष्णम् अपि पूजयामि. अहं रामं पूजयामि. कृष्णम् अपि पूजयामि. वदन्तु. एकमेकं वाक्यम्. अपि शुद्धा. किरण कक्षायां वदति. सन्तोषः अपि वदति. वीणा संस्कृतं पठति. अंजलि अपि पठति. सरलं सम्यक्. वदन्तु. अपि. नीलेशः वसतिगृहं गच्छति. राजेशः अपि वसतिगृहं गच्छति. वसतिगृहं वसतिगृहं. ओके. नीलेशः छात्रावासं गच्छति. अजून जातो. नीलेश आणि राजेश. नीलेशः छात्रावासं गच्छति. राजेशः अपि गच्छति. राजेशः अपि छात्रावासं गच्छति. उत्तमम्. अग्रे. अहं दूरं पश्यामि. बालकः बालकः अपि पश्यति. बालकः अपि दूरदर्शनं पश्यति. अहं दूरदर्शनं पश्यामि. बालकः अपि दूरदर्शनं पश्यति. वस्तुतः भवती दूरदर्शनं पश्यति. अतः सः अपि पश्यति. वस्तुतः भवती पश्यति सः अपि पश्यति इति न. भवती पश्यति अतः सः अपि पश्यति. यदि भवती संस्कृतं पूर्वमेव पठति तर्हि
सः अपि इदानीं किं कुर्वन् अस्ति? संस्कृतं पठन् अस्ति। अस्तु, हा अग्रे। अपि शुद्धा वदन्तु। अरे मिलनः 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 ग्रामम् आगच्छति। अपि अपि शुश्रुतः शुश्रुतः अपि आगच्छति। ग्रामम् आगच्छति। ग्रामम् आगच्छति। मिलनः ग्रामम् आगच्छति, शुश्रुतः अपि ग्रामम् आगच्छति। सरलं, सम्यक्, उत्तमम्। वदन्तु। सर मी हम्म, अहं प्रसादं करोमि प्रसाद मम सखी मम मेकअप सखी मम सखी अपि प्रसादं करोति। उत्तमम्। अहं प्रसाधनं करोमि, मम सखी अपि प्रसाधनं करोति। उत्तमम्। अग्रे। हा, एकमेकं वाक्यं, वाक्यद्वयं द्वयं वदन्तु। सन्तोष, बहु सन्तोष। एकम् इतोपि एकं वाक्यं वदतु। आम् सर्। किरण भगिनी। अहं मन्दिरं गच्छामि, मम उत्तमम्। बालकः अपि मन्दिरं गच्छति। उत्तमम्। अहं मन्दिरं गच्छामि, बालकः अपि मन्दिरं गच्छति। उत्तमम्। वीणा भगिनी। प्रमोदः प्रमोदः वस्त्रं नाही म्हणायचं मला, म्हणजे वस्त्र भंडार वस्त्रभाण्डारं गच्छति। प्रमोदः वस्त्रभाण्डारं गच्छति। अक्षय अपि वस्त्रभण्डारं गच्छति। ओके, उत्तमम् उत्तमम्। सः गच्छति, सः अपि गच्छति। अस्तु, अग्रे। सर मी आम्। अहं मम पुत्राय स्वादिष्ट भोजनं ददामि। ददामि, मम अहं ददामि, अहं स्वादिष्टभोजनं ददामि। भोजनं ददामि। मम पतये अपि स्वादिष्ट भोजनं ददाति। ददामि। सॉरी सर, ददामि। मम पतये अपि स्वादिष्टं भोजनं ददामि। उत्तमं वाक्यम्। अग्रे पश्यन्तु। एव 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 शिशुः दुग्धम् एव पिबति। शिशुः दुग्धं च दुधस् पितो। शिशुः दुग्धम् एव पिबति। शिशुः दुग्धम् एव पिबति। वानरः फलानि एव खादति। वानरः फलानि एव खादति। वानर फळच खातो, बाळ दूधच पितो। देवः मंदिरे एव न किन्तु सर्वत्र। देवः मंदिरे एव न किन्तु सर्वत्र अस्ति। नौका
जले एव तरति चलति नौका जले एव तरति एव परंतु एव सर उगवण्याला काय म्हणतात? उदयति उदयति. उदयति उदयति. सूर्यः हाँ दिनम् एव उदयति. सूर्यः पूर्वदिशायाम् एव उदयति दिशायां दिशा दिक्षु दिशायां पूर्वदिशायाम् एव उदयति सूर्यः दिनम् एव उदयति अस्तु एव. सम्यक् अग्रे व्याघ्रः व्याघ्रः मांसाहार एव खादति व्याघ्रः मांसाहारम् एव खादति अतः ये मांसाहारं खादन्ति ते व्याघ्राः न अग्रे उत्तमं वाक्यं हा वदतु एव रामच सीताच कृष्णच च च च च च अभ्यास एव मर्यादा पुरुषम अस्ति. रामः एव मर्यादा पुरुषोत्तमः अस्ति रामः एव मर्यादा पुरुषोत्तमः अस्ति अग्रे वदन्तु मम एकं बालकः एव अस्ति मम एकः एव बालकः अस्ति मम एकः एव एकः एव बालकः अस्ति अग्रे अग्रे एव ज्ञानात् एव मुक्तिः भवति ज्ञानात् एव मुक्तिः सर एवचं मीनिंग काय आहे सर? च एव च अस्तु अग्रे गुरुम् एवं ज्ञान लभ्यते अहं गुरुतः एव ज्ञानं प्राप्नोमि अहं गुरुतः गुरुपासून अहं गुरुतः एव ज्ञानं प्राप्नोमि सर मम सौंदर्य प्रसादिका एका एव शाखा अस्ति बहवः शाखाः कुर्वन्तु एका एव शाखा अस्ति बहवः कुर्वन्तु एका एव शाखा अस्ति बहवः शाखाः भवेयुः वदन्तु एवच ना सर एव शाखा असते ना एव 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 उत्तमम् एक मिनिट हाँ वदन्तु यदि तर्हि यदि
तर्हि और चेत, यदि तर्हि, यदि वृष्टिः न भवति, यदि वृष्टिः न भवति तर्हि दुर्भिक्षं भवति, यदि वृष्टिः न भवति तर्हि दुर्भिक्षं भवति, यदि तरी, जर पाऊस नाही पडला तर दुष्काळ पडेल, यदि वृष्टिः न भवति तर्हि दुर्भिक्षं भवति, यदि अतिवृष्टिः भवति, यदि अतिवृष्टिः भवति तर्हि किंवा चेत् सर्वनाशः भवति, यदि अतिवृष्टिः भवति तर्हि सर्वनाशः भवति। परन्तु यदि तर्हि इतोपि एकं वाक्यं पठामः। यदि गणेशोत्सवः अस्ति तर्हि किं किं करोति? यदि गणेशोत्सवः अस्ति तर्हि वदन्तु, किं किं करोति? गणेशोत्सवः अस्ति, यदि गणेशोत्सवः अस्ति तर्हि मोदकं करोति, तर्हि मोदकान् करोति, यदि गणेशोत्सवः अस्ति तर्हि मोदकान् करोति। यदि गणेशोत्सवः अस्ति तर्हि अहं गणेशस्य मूर्तिम् आनयामि, अस्तु, पूजा सामग्रीम् आनयामि, यदि गणेशोत्सवः अस्ति तर्हि पूजा सामग्रीम् आनयामि। डेकोरेशनला काय म्हणायचं सर? आपण डेकोरेशनला काय म्हणतो आपण? शोभा सामग्री, सामग्री। हाँ, आपणतः यदि गणेशोत्सवः अस्ति तर्हि आपणतः गणेशमूर्तिं क्रीणामि, यदि अहं पूजा सामग्रीम् आनयामि, आपणतः गणेशमूर्तिं क्रीणामि। भवन्तः किं किं कुर्वन्ति वदन्तु, यदि गणेशोत्सवः अस्ति तर्हि? मोदक झालं सर, त्याच्यानंतर यदि गणेश उत्सवः अस्ति तर्हि अहं पूजा सामग्रीम् आनयामि। अत्रैव अस्ति लिखितं तेच जे तुम्ही म्हटलात ते सर्व, कारण घरी गणपती असतो त्यामुळे हे सर्व। यदि गणेशोत्सवः अस्ति तर्हि सर्वान् गणेशपूजनार्थम् आह्वयामि, तर्हि गणेशपूजनार्थम् आह्वयामि बोलवेन, गणेश पूजेसाठी। जर गणेशोत्सव असेल तर गणेश पूजनासाठी सर्वांना बोलवेन। गणेशोत्सवस्य मूल प्रयोजनम् एव तत् अस्ति, सर्वे एकत्र आगत्य एक भावनया एक ईश्वरस्य पूजनं कुर्मः, एतदेव गणेशोत्सवस्य मुख्य प्रयोजनम् आसीत्। इदानीं किम् अभवत्? यदि गणेश उत्सव अस्ति तर्हि घोषणा देतो ना, घोषणा वदामि। सर, यदि गणेश उत्सव अस्ति तर्हि नैवेद्यम् आरती करोति, नैवेद्यम् आरती च करोमि, नैवेद्यम् आरती च करोमि। आरतीं काय सर? आरतीमच ना, ओके। आरती प्रार्थनां करोमि। यदि गणेशोत्सवः अस्ति तर्हि उपवासं करोमि, प्रसादं च ददामि, उपवासं करोमि,
प्रसादं च ददामि यदि गणेशोत्सवः अस्ति तर्हि आरतीं गायामि आरती प्रार्थना यदि गणेशोत्सवः अस्ति तर्हि गणेशस्य आरतीं गायामि बघायचं पुढे वद पश्यन् समयः अस्ति चेत् पश्यामः एकां कथां कथयितुम् इच्छामि ध्यानेन शृण्वन्तु एकः राजा आसीत् एकः राजा आसीत् पुरा पुरा एकः राजा आसीत् सः राज्यवहनं करोति सः राज्यं वहति राज्यवहनं करोति सः राजा अतीव परिश्रमं करोति अतीव परिश्रमं परिश्रमेण राज्यं चालयति प्रजायाः हितार्थम् अहोरात्रं प्रयत्नं करोति राजा प्रजायाः हितार्थम् अहोरात्रं प्रयत्नं करोति तथापि नूतनाः समस्याः उत्पाद्यन्ते यदि राजा सर्वेभ्यः प्रयत्नं करोति तर्हि अपि नवीनाः नूतनाः समस्याः उत्पाद्यन्ते उद्भवन्ति तदा राजा गुरुं प्रति गच्छति राजा गुरुं प्रति गच्छति गुरुः वने निवसति गुरुः वने ईश्वरस्य ध्यानं करोति जपं करोति तपं करोति कः गुरुः राजा गुरोः समीपं गत्वा स्वस्य राज्यस्य समस्याः वदति अहं बहु प्रयत्नं करोमि अहम् अहोरात्रं प्रयत्नं करोमि तर्हि समस्याः न निवारयन्ति समस्याः राज्यात् बहिः न गमिष्यन्ति किं करणीयं गुरुः वदति यदि बहवः समस्याः सन्ति तर्हि राज्यकारभारं त्यजतु राज्यं त्यजतु यदि बहवः समस्या अस्ति आगच्छतु मया सह तपम् आचरतु मया सह तपतु राजा वदति साधुः वदति तदा राजा वदति राज्यपरिहारेण राज्यत्यागेन समस्याः तु न निवारयन्ति समस्याः तु समस्याः एव मम राज्य परित्यागेन किमपि न भविष्यति अतः राज्यं न परित्यजामि साधुः वदति आम् उत्तमं तर्कम् इदानीं यदि राज्यपालनस्य कृते बहवः समस्याः सन्ति तर्हि भवतः पुत्रं राज्यं ददातु भवतः पुत्रं राज्यं ददातु तेन भवान् मुक्तः भविष्यसि अनन्तरं वने आगच्छतु मिलित्वा ईश्वरं ध्यायावः राजा वदति मम पुत्रः अल्पवयस्कः
किशोरः किशोरः बालकः बृहत् राज्यं चालयितुं न समर्थः तदा साधुः चिन्तयति एषः नृपः राजा स्वयं राज्यं न परित्यजति पुत्रम् अपि राज्यं न ददाति तर्हि किं वदामि इदानीं साधुः चतुरः साधुः पटुः चाणाक्षः बुद्धिमान् साधु सः वदति यदि राज्यपरिवहनस्य बहवः समस्याः सन्ति तर्हि भवान् भवतः राज्यं मां ददातु भवतः राज्यं मां ददातु इदानीं राजा शङ्कायां मग्नः स्वस्य राज्यं कथं ददामि गुरुः पृच्छति न इति कथं वदामि किन्तु राजा नृपस्य गुरोः उपरि अतीव श्रद्धा अतः राजा वदति अवश्यं ददामि यदि गुरुः किमपि पृच्छति तर्हि अवश्यं ददामि साधुः वदति जलम् आनयतु जलं हस्ते स्वीकरोतु जलं हस्ते वदतु इदं राज्यं मम न इदं साधोः स्वाहा साधवे स्वाहा इदं न मम इति वदतु राजा तथैव करोति जलं हस्ते आनीय इदं राज्यं साधवे स्वाहा इदं न मम मम राज्यं साधवे स्वाहा इदं न मम इति वदति जलं भूमौ अर्पयति इदानीं साधुः पृच्छति इदानीं भवान् किं करिष्यति राजा वदति अहं धनकोशात् धनं स्वीकृत्य धनकोशतः धनं स्वीकृत्य विदेशं गत्वा वाणिज्यं करोमि विदेशं गत्वा व्यापारं करोमि साधुः एव साधुः वदति भवान् राज्यं मह्यं दत्तवान् कस्य राज्यं मम राज्यं कस्य धनकोशः मम धनकोशः धनकोशे यत् धनमस्ति तत् कस्य मम तर्हि भवान् मम धनं स्वीकृत्य व्यापारं कर्तुं न अर्हति राजा आश्चर्यचकितः जातः सत्यम् एव राज्यं साधोः धनमपि साधोः क्षम्यताम् अहं भवतः राज्यस्य धनं न स्वीकरोमि साधुः वदति तर्हि इदानीं किं करोति राजा वदति इदानीं राज्यात् बहिः गत्वा किमपि उद्योगं करोमि साधुः वदति इति वा पश्यतु मम समीपे राज्यमस्ति राज्यकारभारं द्रष्टुं कोऽपि समर्थः सहायकः नास्ति अतः मम राज्यं द्रष्टुं भवान् सेवकः भवतु राजा वदति यथा वदति तथैव करोमि इदानीं राजा साधोः राज्यस्य सेवकः अभवत् एकदा साधुः नृपं राजानं प्रति गच्छति वदतु इदानीं राज्यं कथं चलति राजा वदति
किं वदामि बहवः समस्याः सन्ति चौराः अत्र तत्र चोरयन्ति युवकाः व्यसनाधीनाः भवन्ति महिलाः पीडिताः सन्ति पुरुषाः व्यसनानि कुर्वन्ति बहवः समस्याः लाभः हानिः सुख दुःख सर्वम् अस्ति अहं तु बहु दुःखी अस्मि साधुः वदति किं वदन् अस्ति एतद् भवतः राज्यं न भवान् अत्र सेवकः अतः राज्यस्य चिन्ता भवतः चिन्ताः समस्याः न सन्ति भवान् सेवकः इति श्रुत्वा नृपः पुनः जागृतः नृपः पुनः ज्ञानेन बोधितः नृपः राजा अवगच्छति एतत् राज्यं मम न अहं तु अत्र सेवकः राज्यस्य परिपालनार्थम् अहं सेवकः अतः राज्यस्य हानिः लाभः न मम हानिः न मम लाभः तस्मात् दिनात् राजा दुःखेन विना आनंदेन राज्यकारभारं करोति किमर्थं करोति राजा राज्ञः नृपस्य राज्यं न नृपः तत्र सेवकः राजा अवगतवान् इदं न मम इदं मम न इति शब्दत्रयं जीवनपरिवर्तनं कृतवान् शब्दत्रयं जीवनपरिवर्तनं कृतवान् के शब्दाः इदं मम न अहम् अत्र सेवकः ईश्वरः एतत् सर्वं सेवार्थं मह्यं दत्तवान् अत्र किमपि मम नास्ति एतत् शरीरं मम अस्ति वा अहं वदामि मम शरीरं मम नास्ति कदापि एतत् शरीरं जीवः त्यक्त्वा गमिष्यति शरीरं मम नास्ति एतत् पुत्रः भार्या पतिः मम अस्ति वा यदि शरीरम् एव मम नास्ति तर्हि शरीरस्य सम्बन्धिनः कथं मम अस्ति मम पुत्रः नास्ति भवतः पुत्रः अस्ति चेत् लग्नस्य अनन्तरं कथं भवत्याः दूरं गच्छति भवतः दूरं गच्छति अत्र कोऽपि भवतः नास्ति कोऽपि भवत्याः नास्ति भवान् अत्र सेवार्थम् अस्ति इदं न मम यदि एतद् भावः मनसि अस्ति तर्हि जीवने दुःखम् एव न भवति यदि मम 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 इति आसक्तिः अस्ति तर्हि सर्वत्र सदा दुःखम् एव भविष्यति यथा राजा अवगतवान् इदं मम न तथा वयम् अपि अवगच्छेयुः इदं मम न अहम् अत्र सेवार्थम् अस्मि तर्हि जीवने दुःखानि कष्टानि न भवन्ति उत्तमा कथा इदं न मम काहीच माझं नाहीये जे काही मला मिळालेलं आहे देवाने मला दिलेलं आहे
त्याचा चांगला वापर करून मी देवाला परत द्यायचे. असं इंग्रजी भाषेमध्ये म्हणतात, व्हॉट एव्हर वी हॅव दॅट इज गिफ्ट फ्रॉम गॉड. व्हॉट एव्हर वी डू विथ व्हॉट वी हॅव इट इज आवर गिफ्ट टू गॉड. काय वाक्य. व्हॉट एव्हर वी हॅव इट इज गॉड्स गिफ्ट टू अस. व्हॉट एव्हर वी डू विथ व्हॉट वी हॅव दॅट इज आवर गिफ्ट टू गॉड. आपल्या जीवनात जे काही आहे ते देवाने दिलेलं बक्षीस आहे. त्या बक्षिसाबरोबर आपण जे काही करू ते आपण देवाला दिलेलं आहे. मम न. ज्ञानेश्वर महाराज ज्ञानराजः ज्ञानेश्वरीमध्ये एकम उत्तमम उदाहरणं ददाति. तत् उदाहरणं कथयित्वा विरमामि. ज्ञानेश्वर महाराजः वदति, लग्नसमारम्भे पिता कन्यादानं करोति. पिता कन्यादानं करोति. कन्यादाने पिता वदति, एषा पुत्री मम न, इदं न मम दानं करोति. कन्यादानं. पतिः वदति, एषा मम, अद्य आरभ्य एषा मम. यदा पुत्री लग्नं कृत्वा पतेः गृहं गच्छति तर्हि पितुः कोऽपि समस्या नास्ति. पुरा अद्य लग्नस्य अनन्तरमपि समस्या, लग्ने अपि समस्या, समस्याः एव समस्याः. पुरा यदि पुत्री पितुः पतेः गृहं गच्छति तर्हि पिता मुक्तः. किमर्थं मुक्तः? पिता उक्तवान्, इदं न मम. अग्रिमदिनतः पतेः समस्याः एव. किमर्थं? पतिः उक्तवान्, एषा मम. पिता उक्तवान्, इदं न मम. यः इदं न मम उक्तवान् सः मुक्तः. यः मम इति उक्तवान् सः बद्धः. यदि जीवने मोक्षम् इच्छति तर्हि अहं सेवकः न तु स्वामी. अहं न स्वामी, अहं सेवकः इति भावनया जीवनं यापयन्तु. जीवने समस्याः न भविष्यन्ति. अस्तु, अत्र उत्तमा कथा. ओम शांति शांति शांतिः. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांतिः. हरिः ओम.